नमो वेङ्कटेशाय। नमो वेङ्कटेशाय। नमो वेङ्कटेशाय। नमो वेङ्कटेशाय। नमो वेङ्कटेशाय। वेङ्कटेश ननाथो ननाथ सदा वेङ्कटेश स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। सोमो अर्षति विष्णवे विशन्तो काया नो ददातस्पभ्यं सोम विश्वतः आपावस्पसहस्रिणं ये सोमासः परावती अर्वावती शन्वरे ये वादश्रयणावाति या आर्चिके मध्ये वस्त्यानां ये वा। ఓం నమో వెంకటేశాయ. శ్రీవారి కళ్యాణోత్సవంలో పాల్గొన్న భక్తులందరూ కూడా సంకల్పం చెప్పుకోవాల్సింది నేను చెప్పిన విధంగా అందరూ తిరిగి చెప్పవలను. శ్రీ గురుభ్యో నమః. శ్రీయః కాంతాయ కళ్యాణ నిదయే నిదయేర్తినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ తే నమః. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్న ఉపశాంతయే. హరి ఓం. శ్రీ గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య శ్రీ మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయ పరార్థే శ్రీ శ్వేతవరాహ కల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే శతాబ్దే మేరోః దక్షిణే పార్శ్వే శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే శ్రీ శ్రీనివాస స్వామినః దివ్య సన్నిధౌ అస్మిన్ దేశే వర్తమానేన వ్యావహారిక చాంద్రమానేన ప్రభవాది షష్ఠి సంవత్సరాణం మధ్యే శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ శ్రీ శ్రీనివాస స్వామినః ప్రీత్యర్థం మమ గోత్రోద్భవస్య. భక్తులందరూ కూడా మీ యొక్క గోత్రం చెప్పుకోవాలి. నామధేయస్య. ఇప్పుడు మీ పేరు చెప్పుకోవాలి. ధర్మపత్ని సమేతస్య. ఇప్పుడు మీ భార్య పేరు చెప్పుకోవాలి. సహ కుటుంబానాం. ఇప్పుడు మీ కుటుంబ సభ్యుల పేర్లు ప్రార్థనలను స్వామివారికి విన్నవించుకోవాలి. సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ పురుషార్థ ఫలసిద్ధ్యర్థం ఇష్ట కామ్యార్థ సిద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామినః కరుణాకటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం శ్రీభూమి నీలా సమేతస్య శ్రీ శ్రీనివాస స్వామినః కళ్యాణోత్సవం శ్రీ వైకానస భగవత్శాస్త్ర మార్గేణ ఆచార్యముఖేన అహం కారయిష్యే సర్వం శ్రీ శ్రీనివాసార్పణమస్తు. ओ वेंकटेशाय। भगवान श्री वेंकटेश्वर स्वामी बालाजी की जय हो। ఏడుకొండలవాడ గోవింద గోవింద వెంకటరమణ గోవింద గోవింద। भगवान श्री वेंकटेश्वर स्वामी महाविष्णु के अवतार परब्रह्म तिरुमला के पवित्र पर्वत पर प्रकट हुए हैं। इस कलयुग में सभी जीवों को तारने के लिए वेंकटाद्रि समम स्थानम ब्रह्मांडे नास्ति किंचन वेंकटेश समो देवो न भूतो न भविष्यति। भगवान वेंकटेश्वर स्वामी का दर्शन करके जन्म जन्मों के पाप कट जाते हैं और हमें मुक्ति मिल जाती है। भगवान अत्यंत कृपालु हैं। उनका यह कल्याणम अभी हम देख रहे हैं सीधा प्रसारण द्वारा श्री वेंकटेश्वर भक्ति चैनल के माध्यम से, जिसका संचालन तिरुमला तिरुपति देवस्थानम्स TTD द्वारा किया जाता है। यह परम पवित्र कल्याणोत्सव, इसकी परंपरा का शुभारंभ किया था श्री अन्नमाचार्य महाराज, ताल्लपाका अन्नमाचार्य महाराज ने लगभग 600 वर्ष पहले 15वीं शताब्दी में। भगवान का यह परम पवित्र कल्याणम यानी कि उनका विवाह माता श्रीदेवी जो कि महालक्ष्मी की अवतार हैं और माता भूदेवी हमारी जो धरती माता है, इन दोनों के साथ एक साथ उभय देवियों के साथ उनका यह परम पवित्र कल्याणोत्सव संपन्न हो रहा है। भगवतो बलेन भगवतो वीर्येण भगवतस्ते साबोधकर्मणा भगवतानुगृहीतो भगवतानुध्यातो भगवन् ध्यात्वा भगवत्कर्म करिष्यामि तद्भगवानुन्नतां प्राणानागम्याम्। अस्यां शुभतो श्रीवदाग्नगा भगवत्कैङ्कर्यरूपं श्रीमन्नारायणप्रीत्यर्थं असदेवदेवस्य भगवतो नारायणस्य श्रियप्रदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य शेषाचलनिवासिनः श्रीभूमिनीलासमेत श्री श्रीनिवासस्वामिनः प्रीत्यर्थं श्री वैकानसभगवच्छास्त्रोक्तमार्गे वैवाहिक महोत्सवकर्माङ्गं सद्योगकर्माङ्गं रक्षामकर्माङ्गम् उपासनाग्नौ आघाकर्माङ्गं माङ्गल्यकर्माङ्गं प्रधानहोमकर्माङ्गं राजहोमकर्माङ्गं सर्वोपकरणसद्यर्थं प्रत्यर्थं सर्वत्र प्रोक्षणार्थं पुण्यावाचनं करिष्ये। आदौ विश्वक्सेनाराधनं करिष्ये, तदङ्गं करकाराधनं करिष्ये। ओम धाराशेषो सरत्सरित्स परिपूर्तेषो अपोगणन पदपादयस्य गुणं दत्ताकं सुरगं सर्मा इदमपस्यवा श्रुतमा शान्ता शान्तमा शुभाशुतमा पूता पुततमा पुण्या पुण्यतमा मेत्या मेत्यतमा अमृता अमृतरसाः पूता ब्रह्मपवित्रेण पूता सूर्यस्य रश्मिभिः। ఓం ఏతే శతంబరణగే సహస్రం మిట్టిగా పాశా శతాః పురుత్ర हेभ्यविश्वे देवा अमुञ्चतमृतस्वस्य नरके पाञ्चवति कमवाहयामि जले वरुणमवाहयामि वचे समवाहयामि रक्ताम्बतरमवाहयामि गणस्पतिमवाहयामि वरुणागमः इदमासनं वरुणागमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि याचनीयं समर्पयामि वरुणागमः पुण्यपुष्पैः पूजयामि वरुणागमः गुणोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि विश्वक्सेनं चतुर्बाहुं शङ्खचक्रसमन्वितं जगापतिं स्वर्गकेतं सुपुष्परदवाहनं त्वमाग्नेयोगस्मात् विश्वे सदात्तं मयितो निशम्भो वीराजन्ते सुणदत्तां त्रैषामधेशोपदानामनादिः यामेषस्तां धृतां दधातु पद्माकमण्डले वंशक्षरमवाहयामि शान्तमवाहयामि हरमवाहयामि अमितमवाहयामि नित्यानभागिनमवाहयामि सत्पत्नीं सूत्रवतीमवाहयामि वामे जयामवाहयामि विश्वक्सेनाग्रमः तिलवासनं विश्वक्सेनाग्रमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि विश्वक्सेनाग्रमः पुण्यपुष्पैः पूजयामि विश्वक्सेनाग्रमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि सुपुण्याहं वाचकिष्ये वाच्यतां सुपुण्याहं करोमि कुरुष्म वसुध प्रोक्षितम् अस्तु प्रजापति प्रगतां प्रगतां भगवान् प्रजापतिः सां यन्तघोराणि सां यन्तपापाणि सां यन्त्वादीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि सां यन्तघोराणि सां यन्तपापाणि सां यन्त्वादीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि सां यन्तघोराणि सां यन्तपापाणि सां यन्त्वादीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि अतो देवा अवन्तनागता विष्णुर्विचक्रमे पृथिव्या सप्तदाभिः इदं विष्णुर्विचक्रमे त्रेधानिदते पदं समोढमस्यमागुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि वस्सदगतावतानि पस्पसे इन्द्रस्य गज्जस्सखा तद्विष्णोः प्रवं पदकं सदा पश्यन्ति सूरयः दिवीव चक्षुरादतं तद्विप्रासाय मन्यवाचाग्रवागं वस्यविन्दते विष्णोर्हत्परमं पदं भद्रं कन्नेभिः शृणुयाम देवा भद्रं पश्ये माक्षविचत्राः स्तरैरङ्गैः सुष्ठुवागुंसस्तनोभिर्वशेम देवगितं गदागहो पदमण्णसरदो अन्ति देवागत्राणश्चक्राजरसं तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मत्या त्रिषता गर्गन्तोः अजन्तदक्षमितर्माता सपिता सपुत्रः विश्वे देवा अतिपुत्रं यद्वत्कुर्वेद विषं यदा वै सूर्यवदेति अथ नक्षत्रं नयति यावत् सूर्यो गच्छेत् यत्र गण्यं पश्येत् तावत् कुर्वीत यत्कारी स्यात् पुण्याय कुरुते प्राणानागम्य अस्यां श्रुतो शृणोत्सवनः वैवाहिकमहोत्सवकर्माङ्गं पुण्याकर्णे पुण्याहं भवन्तो ब्रुवन्तो पुण्याहं क्रमणास्तु पुण्याहं भवन्तो ब्रुवन्तो पुण्याहं क्रमणास्तु पुण्याहं भवन्तो ब्रुवन्तो पुण्याहं क्रमणास्तु स्वस्ति न इन्द्र वृत्रस्वादस्तु न पूषा विश्ववेदाः स्वस्तिरस्तार्क्षोरिष्टनेमि स्वस्ति नो बृहस्पतिर्ददातु प्राणानागम्य अस्यां श्रुतौ श्रीनिवासपुनः वैवाहिकमहोत्सवकर्माङ्गं पुण्याकर्णे पुण्यामस्ति भवन्तो ब्रुवन्तो क्रमणे स्वस्ति पुण्यामस्ति भवन्तो ब्रुवन्तो क्रमणे स्वस्ति पुण्यामस्ति भवन्तो ब्रुवन्तो क्रमणे स्वस्ति वृद्ध्यास्महव्यै नमसोमसद्या मित्रं देवं प्रतिगन्नोऽस्तु अनुरातान् विषा वर्धयन्तः कृतञ्जीव्यं सर्वतः वीराः प्राणानागम्य अस्यां श्रुतौ श्रीनिवासपुनः वैवाहिकमहोत्सवकर्माङ्गं पुण्याकर्णे पुण्याहं वृद्धिं भवन्तो ब्रुवन्तो कर्मरचितां पुण्याहं वृद्धिं भवन्तो ब्रुवन्तो कर्मरचितां पुण्याहं वृद्धिं भवन्तो ब्रुवन्तो कर्मरचितां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोगष्टामि अरुवस्थानवोर्जयदातनाम् आपो जनगता जनः पवमानस्वज्रः पवित्रदर्शनिः यः पोता सपनातमां पुनन्तमादेव जनाः पुनन्तमनवोधिगां पुनन्त विश्व आगमः तदवेद पवित्रवद पवित्रेण पुनाहिम शुक्रेण देवतीत्यत् अग्ने कृत्वा कृतो कुम्भृणो यत्ते विवित्तपक्षुषे अग्ने वितमन्तनां ब्रह्मतेन पुणीमहे उभाभ्यां देवसवितः पवित्रेण सवेण च विदं ब्रह्म पुणीमहे वैस्वदेवे पुणते दैव्याघात् यस्य भक्वे स्तनवा वेतपुष्टाः तगांसमात्येषो वयग्स्यामतगौरगीणां वैस्वानरोऽसविर्मापणातो पादप्राणेने सर्वमघोभोः या वा पृथिवी पगसापगाभिः ऋतावरे यज्ञे मा पुणीतां बृहद्भ्यः विदस्त्रिभिः वरसिष्ठैर्देवमुण्डभिः आग्ने दक्षये पुणाहिमां येन देवा अपुणता येनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा। इदं ब्रह्म पणीमहे यः पवमाणीरत्येति ऋषिभिः वसं सर्वकं सभूतमश्नाति सहितं मातरिष्मणा पवमानीर्यमत्येति ऋषिभिः वसं तस्मै सरस्वती दुघे क्षीरकं सर्पिर्मदोदकं पवमानी स्वस्यगने हुतगागे पयस्वते पुटिभिः संवृतो रसः ब्राह्मणे श्रमृतकं मितं पवमाने दिशन्तनः इमं लोकमतो अमं कामान् समर्थयन्तनः देवैः समावृताः पवमाने स्वस्यगने हुतगागे कृतश्चितः पुटिभिः संवृतो रसः ब्राह्मणे श्रमृतकं मितं येन देवा पवित्रेण आत्मानं प्रणते सदा तेन सहस्रधारेण पवमान्यपणन्तु मां प्राजापत्यं पवित्रं तदाद्यामकं हिरण्मयं तेन ब्रह्मविदामयं भूतं ब्रह्म पुणीमहे इन्द्रस्य नीते सगमा पुनातो सामस्वस्त्यामृणः समीक्ष्या यमो राजा प्रणा विप्रणा तदवेदामोर्जगन्त्याप्नातो तच्छम्यो रावणीमहे गातुं यज्ञागां गातुं यज्ञपतके दैवी स्वस्तिरस्त्रः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातुभेषजं षण्णो अस्तद्यपदे सञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। प्राच्यां देवार्पितो मार्जगन्तां दक्षिणायां दशमाषा पितरो मार्जगन्तां प्रतीच्यां दिशिग्धः प्रथमो मार्जगन्तामदीच्यां दिश्यापवोषधगो वनस्पतगो मार्जगन्तामूर्ध्वागां यज्ञः संवत्सरो यज्ञधर्मार्जगन्ताम् अदोदरादरेर्नाघेभ्यो मार्जगन्ताम् अणोरणीयान् मगतो महीयानात्मा गुहायां निगतोऽसु जन्तोः तमकृतं पश्यति वेतशोको धातुप्रसादात्ममानमीशं सप्त प्राणा प्रभवन्ति तस्मात् सप्ताचितः समितः सप्त जिह्वा सप्त इमे लोका यर्चरन्ति प्राणा गुहासगां निगिताः सप्त सप्त अतः समुद्रागृहस्य सर्वेऽस्मान् स्यन्दन्ते सिन्धवः सर्वरूपाः वरुणाक्रमः विश्वक्सेनाक्रमः पुनःपाद्यं पुनरर्घ्यं पुनराचमनीयं समर्पयामि यथासुखं यथास्तवं तिष्ठापयामि सुवनार्थं क्षेमाय पुनरागमनाय च। अभी भगवान वेंकटेश्वर स्वामी के सर्वसेनाध्यक्ष विश्वक्सेन महाराज की पूजा संपन्न हुई और उनके बाद वरुण देव की भी पूजा की गई, जिससे कि वरुण देव जलाधिपति हैं, जल देवता हैं। संसार के सृष्टि के समस्त पवित्र नदियों के जल का आह्वान किया गया और उस रजत पात्र के में स्थित उस जल में आह्वान हुआ। अब अंकुरार्पण का यह पवित्र कार्यक्रम संपन्न किया जा रहा है। मिट्टी के पात्रों में नौ धान्यों के बीजों को डाल करके जल सिंचन उसी पवित्र जल से सिंचित किया जाएगा और तुलसी पत्र, पुष्प, तांबूल इत्यादि से आच्छादित करके अंकुरण के लिए उसे रखा जाएगा। इसे ही अंकुरार्पण कहते हैं। यह शुभारंभ है उत्सव का। यह कल्याणोत्सव है, भगवान का विवाह उत्सव है माता श्रीदेवी एवं माता भूदेवी के साथ। नित्य प्रतिदिन दोपहर 12 बजे यहाँ पर तिरुमला के पवित्र पर्वत पर यह संपन्न किया जाता है। वेंकटाद्रि समं स्थानं ब्रह्मांडे नास्ति किंचन, वेंकटेश समो देवो न भूतो न भविष्यति। यह वचनम पूरे विश्व को विदित है। कलयुग में केवल गोविंद नाम स्मरण से ही मुक्ति मार्ग प्राप्ति मानने वाले भक्तों द्वारा सुलभता पूर्वक पहुंचने का स्थान है कलयुग वैकुंठ। आदिवराह क्षेत्र के नाम से पुकारे जाने वाले भगवान श्रीनिवास का यह तिरुमला क्षेत्र। भगवान वेंकटेश्वर के दर्शन सकल भव भयों का नाश करता है। भगवान वेंकटेश के नाम स्मरण से सकल पापों का हरण हो जाता है। इसीलिए वेम प्राहुः सर्व पापानि कटस्थ दाह उच्यते कहकर पुराणों में वेंकटेश तत्व को वर्णित किया गया है। वे सदा भक्तों को कहते हैं कि मेरे चरण में शरण लो, समर्पित हो जाओ। यदि तिरुपति तिरुमला में आपने मूल विराट मूर्ति के दर्शन किए हों तो वहाँ पर आप देखेंगे कि भगवान का दाहिना हाथ उनके स्वयं के चरणों की ओर इंगित कर रहा है। अस्यां श्रोतो श्रीनिवासस्वनः वैवाहिक ये महोत्सव संदेश दे रहे हैं रक्षाबंधन पूजां च कि करिष्ये। चरणों में ओम शन्नोदत्तां सोजकर्तां स्वयं परकरे मृतके मृतांगां। ओम शेषमवाहयामि, सहस्रेशमवाहयामि, अनन्तमवाहयामि, नागरजमवाहयामि, शेषाग्रमः इदमासनं शेषाग्रमः पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि, शेषाग्रमः पुण्यपुष्पैः पूजयामि, शेषाग्रमः गुडोपहारं निवेदयामि, ताम्बूलं समर्पयामि, शेषाग्रमः सर्वोपचारान् समर्पयामि। ओम स्वस्ति तामस्य नाभग स्वस्ति देवेन्द्र निर्वणः स्वस्ति भूषा सुरोधातरः स्वस्ति ज्ञावा पृथिवी सुचेतुना स्वस्तगे वयब्रुवामहै समं वस्ति भुवनस्य गस्पतिः बृहस्पतिं सर्वगणं स्वस्तगे स्तग आदित्यासो भवन्तनः विश्वे देवानो अद्य स्वस्तगे वैश्वानरो वसुरग्निः स्वस्तगे देवा अवन्तर्भव स्वस्तगे स्थिरो रुद्रपात्तं हासः स्वस्तिमित्रा वरुणा स्वस्तिपत्ये रेवती स्वस्ति नगेन्द्रश्चाग्निशस्त्रोदिते कृते स्वस्ति बन्धामनुसरेम सूर्याचन्द्रमसा आविव पुरदताग्नता जानता सङ्गमेमहि स्वस्तगणन्तार्क्षमर्षणे महद्दोतं वागसं देवतानाम् असुरग्नमिन्दसकं समत्स बृहद्यसो नाविमिवारुहेम अं होमुचमाङ्गिरसङ्गयञ्च स्वस्यात्रेयं मनसा चितार्क्षं प्रयतवाणि शरणं प्रपद्ये स्वस्ति सम्भादे शुभयन्नो अस्तु शुभगं शुभम्। ओम नमो वेंकटेशाय। भगवान वेंकटेश्वर स्वामी बालाजी को अब रक्षाबंधनम बांधा जाएगा उनके दाएं हाथ में। वे वर रूप में हमें दर्शन दे रहे हैं भगवान, और दोनों माताओं, दोनों वधुओं को, माता श्रीदेवी एवं माता भूदेवी को भी रक्षाबंधनम बांधने के उपरांत अर्चक स्वामी को भी रक्षाबंधनम बांधा जाएगा, जिससे कि वे इसे इस परम पवित्र कल्याणम को निर्विघ्न होकर के संपन्न कर सकें। भगवान वेंकटेश्वर स्वामी का यह सर्वमंगल स्वरूप हम दर्शन कर रहे हैं। आइए हम पूर्ण हृदय से, संपूर्ण भक्ति भाव से, सांसारिकता को त्याग कर भगवान के चरणों में अपने हृदय को स्थिर करें। देखिए भगवान का यह परम पवित्र स्वरूप, आहा कितना सुंदर स्वरूप है। हम कितने सौभाग्यशाली हैं कि ब्रह्मांड का सर्वाधिक पवित्रतम विवाह हम देख रहे हैं। परमपिता का विवाह है यह। परम दयालु, परम कृपालु भगवान श्री वेंकटेश्वर स्वामी बालाजी परमानंद के स्रोत हैं। श्रवण नक्षत्र में मकर राशि में प्रकटित एवं भरद्वाज गोत्र में भगवान का अवतरण हुआ है। यद्यपि सभी गोत्रों, सभी राशियों, सभी नक्षत्रों के अधिपति हैं स्वामी श्री वेंकटेश्वर स्वामी बालाजी, महाविष्णु के अवतार पर ब्रह्म हैं। समस्त सृष्टि के कण कण में समाहित होकर के सबका अनुपालन कर रहे हैं भगवान। उनके चरणों में बारंबार प्रणाम करें, क्योंकि जीव जो है वह परमात्मा का नित्य दास होता है। हमें केवल उनकी दासता करनी है, उनके प्रति अपने भक्ति को प्रकट करना होगा, सच्ची भक्ति को, और संपूर्ण श्रद्धा, आस्था, विश्वास के साथ हमें समर्पित होना होगा उनके चरणों में। ये देखिए, ये रक्षाबंधनम भगवान के दाहिने हाथ में अर्चक स्वामी बांध रहे हैं। वर रूप में उन्हें दूल्हे के रूप में अलंकृत किया गया है। भगवान परमात्मा श्री वेंकटेश्वर स्वामी बालाजी की जय कहते हुए अपने मन को पूर्णतः उनके चरणों में झुकाएं, स्थापित करें, तब जो है भगवान प्रसन्न होंगे और हमें परमानंद प्रदान कर देंगे। भगवान कहते हैं कि केवल तुम्हारा मन मुझे दे दो। मन एव मनुष्यानाम कारणम बंध मोक्षयो। यही मन हमें बंधन में भी डालता है। त्रिगुणात्मक इस सतरज तम से निर्मित प्रकृति को हम इसी माया के अधीन रहे हैं, मायाधीन रहे हैं अनादिकाल से। अनादिकाल से अनंत जन्मों में हम माया में ही आनंद ढूंढते रहे। माँ बाप, भाई बहन, पद प्रतिष्ठा, धन, ओहदा, ये सब हम सोचते रहे कि इसी में आनंद है। लेकिन हमें अनादिकाल से अनंत जन्मों में कभी मिला नहीं यह आनंद। केवल हम भटकते रहे और अभी भी हम भटक ही रहे हैं। लेकिन हम लोगों के साथ सबसे बड़ा सौभाग्य यह है कि हम अभी मनुष्य योनि में हैं। यह योनि ऐसे नहीं मिला करती, कई कल्पों के बाद मिलती है यह योनि। कई करोड़ों अरबों वर्षों के बाद एक बार भगवान करुणा करके हमें मनुष्य योनि देते हैं। क्योंकि मनुष्य योनि क्यों इतनी महत्वपूर्ण है? वो इसलिए है कि मनुष्य योनि में ही हम कर्म कर सकते हैं। बाकी अन्य योनियां जो है, वो सब भोग योनियां हैं। अधम काम करेंगे, पाप करेंगे, तो अधम योनियों में कुत्ते, बिल्ली, कीड़े मकोड़े बनकर भुगतना पड़ेगा हमारे बुरे कर्मों को। और अच्छे कर्म करेंगे तो अच्छे अच्छे योनियों में जाएंगे, देवता तक बन जाते हैं। लेकिन मनुष्य योनि में यद्यपि कर्मों को भोगना तो पड़ता है, लेकिन इसमें हम कमाई कर सकते हैं, पुण्य कर सकते हैं, भक्ति कर सकते। सबसे बड़ा जो हमारा कर्तव्य है, वह है भक्ति, भगवान के चरणों में पहुंचना। सात्विक कर्म करेंगे तो सुख मिलेगा, राजसिक कर्म करेंगे तो मनुष्य योनि अथवा यह सुख दुख से मिलित मिश्रित योनि मिलेगी। लेकिन भक्ति करेंगे तो हमको भगवान का दिव्य लोक मिल जाएगा और सदा सदा के लिए हम आनंदित हो जाएंगे। अब अर्चक स्वामी अपने स्थान पर अग्निदेव को प्रकट करके भगवान के विवाह को आगे बढ़ाया जाएगा। परम पवित्र यह विवाह है, इसका आनंद लीजिए। यह इस सौभाग्य को पूर्णतः आत्मसात करें। भगवान का यह परम पवित्र कल्याणम जो है, हमको मिला है देखने का दर्शन, इसलिए हमें जो है इसे पूर्णतः इसका लाभ लेना ही होगा। ऐसा अवसर बार बार नहीं मिलता। ये हमारे अनंत जन्मों का पुण्य फल है कि हम भगवान के इस परम पवित्र कल्याणम का दर्शन कर पा रहे हैं। भगवान सदा ही हम सबको हमें सदा ही कृतमस्यान्नं कृतप्रदस्तासृगतो कृतं पिबन् सिगजायक्षिदेवान् अतिरमन्यस्मा उतिरमन्यस्मा सहस्तिरमन्यस्मा देवसवितः प्रसुमा तत्सुतर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विधीमतस्तरुचो वेन आवह स भूत्न्यापमा अस्य विष्टासितश्चोदशिवः। ॐ ब्रह्मणमवाहयामि, प्रजाजमवाहयामि, हिरण्यगर्भमवाहयामि, पितामहमवाहयामि, ब्रह्मणे नमः। इदमासनं सोमाधेनकं सोमो अर्वन्तमासकं सोमा वीरं कर्मण्यं ददातु साधन्यं विदत्तकं सवेयं पुत्रशृण्यदासु तस्मै। ॐ सोममावाहयामि, यज्ञाङ्गमवाहयामि, इन्दुमवाहयामि, चन्द्रमवाहयामि, सोमाय नमः। इदमासनं ब्रह्म सोमादिभ्यो नमः। पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि। ब्रह्म सोमादिभ्यो नमः। पुण्यपुष्पैः पूजयामि। ब्रह्म सोमादिभ्यो नमः। गुडोपहारं निवेदयामि, ताम्बूलं समर्पयामि, सर्वोपचारान् समर्पयामि। ब्रह्मन् प्रोक्षिष्यामि, सोम प्रोक्षिष्यामि। प्रोक्षयज्ञं देवतावर्धयत्तन्नाकस्य पृष्ठे यजमानो वस्तु सप्तऋषीणागं सुकृतान्मितलोकस्तत्रेमं यज्ञमानं च देहि। ॐ प्रोक्ष पात्रादादावमादाय पवित्रे स्तो वैष्णव्ये स्तो यज्ञे स्तो वायुभूते स्तो विष्णोर्मनसा भूते स्तो यज्ञस्य पावने स्तः। दिवे त्वा अन्तरिक्षागत्वा पृथिव्यै त्वा पोषागत्वा आदित्यव्यञ्जनमसि पूर्णां प्रसन्तास्तृणामि पाठस्थं देवेभ्यः विष्णोस्तुपोऽसि इति प्राच्यां। दक्षिणतो विष्णुहस्तोपासे उत्तरतो विष्णुहस्तोपासे पश्चिमतो विष्णुहस्तोपासे विष्णुमवाहयां महाविष्णुमवाहयां सदा विष्णुमवाहयां व्यापरणमवाहयामि श्रुतासि कृतासि ध्रुवासि तारुणासि वनस्पत्यो देवेभ्यः छन्दस्वा पृथिव्यापो गृहीष्यामि पवागन्नाथ सवागन्नाथ ब्रह्मण्णप प्रणेष्यामि यजमानवाचं यच्छ सोमाप प्रणेष्यामि यजमानवाचं यच्छ प्रणययज्ञं देवतावर्धयत्तन्नाकस्य पृष्ठे यजमानो अस्तु सप्तऋषीणागं सुकृतां मित्रलोकस्तत्रैवमानं च देहि ॐ प्रणग को वो युनक्तु स वो युनक्तु संविढन्तां दृढपात्राणि देवगिज्जागे दक्षिणप्रणतो ब्राह्मणतीर्थेन प्रजातिमवाहयां ब्रह्मणमवाहयामिन्द्रमवाहयाम् अग्निमवाहयां सोममवाहयामि अग्निशोमनवाहयां ब्रह्मणमवाहयामिन्द्रमवाहयां सोनवाहयां मृतमवाहयां रुद्रणवाहयामि अपौपस्पस्यां श्रीविष्णुमवाहयां बृहस्पतिमवाहयां मित्रमवाहयां मृणमवाहयाम् आदित्यनवाहयां असुरमवाहयां पूषणमवाहयामि कक्षमवाह कक्षे सोमवाहयामि औपासि विश्वान् देवान् सर्वदेवान् आज्यपात्रे ब्रह्मणे इन्द्राय वसुभ्यो षण्डरपामि मरुद्भ्यो षण्डरपामि रुद्रेभ्यो षण्डरपामि आवौपस्पस्यां महाविष्णवे षण्डरपामि बृहस्पते षण्डरपामि मित्राय षण्डरपामि वरुणाय षण्डरपामि आदित्येभ्यो षण्डरपामि असुभ्यां षण्डरपामि पूष्णे षण्डरपामि कक्षाय षण्डरपामि अक्षये सोमाय षण्डरपामि औपासज्ञ षण्डरपामि विश्वेभ्यो देवेभ्यो षण्डरपामि स्वदेवेभ्यो षण्डरपामि आज्यं त्रिप्रदर्शयामि चिरं त्रिप्रदर्शयामि अग्ने ज्योतिरसि समिधः स्वाहा अमृतमसि वारुणमसि अन्तर्गं भक्षो अन्तरिता अरातयः प्रत्युष्टकं रक्ष प्रत्युष्टा अरातयः चित्पतिस्थापनात् त्वच्छिद्रेण पवित्रेण वसः सूर्यस्य तस्मै स्वाहा वाक्पतिस्थापनात् त्वच्छिद्रेण पवित्रेण वसः सूर्यस्य तस्मै स्वाहा देवस्त्वा सवितापनात् त्वच्छिद्रेण पवित्रेण वसः सूर्यस्य तस्मै स्वाहा करसम्पूर्णवा सविधो गृहीत्वा मूलाघ्राभ्यां कृतज्ञस्पर्शयित्वा अभ्यच्छ अक्षताम् आद्य चरुभिः इमामे नमस्सन्तो इन्द्राय नमः अग्नये नमः यमाय नमः नृतगे नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः प्रभवाय नमः उताश्रे नमः कृष्णवर्तने नमः देवमुखाय नमः वैश्वानराय नमः यज्ञपुरुषाय नमः अयुतिरमुन्यस्वा अनुतिरमुन्यस्वा स्वस्तिरमुन्यस्वा देवसवितः प्रसुवा ॐ अयन्तयत्व आत्मततवेदस्थेनेत्यः समर्थस्व चेऽर्धवर्धगतास्मानमतियासंवत्सेनान्नात्येन समेतय स्वाहा आयुर्व्यादाग्नेकान्तं प्रजापतये स्वाहा ऋत्याधीशानान्तमिन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निशोमाभ्यग स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इन्द्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा आवस्या श्रीविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा असुभ्यां स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कृषये सोमाय स्वाहा औपासनज्ञाय स्वाहा स्वयं देवेभ्य स्वाहा स्वाहा द्रव्यादगार्याचरं सावित्र्या गृहीत्वा च पाव्यागते ज्योति ॐ भूः स्वाहा ॐ भुवः स्वाहा ॐ शिवः स्वाहा ॐ भूर्भुवः स्वाहा अवितिरमुक्स्तादिरमुक्स्तादिवसविधप्रासाभिः प्राणानागम्याम् अस्यां श्रुतौ श्रीमदस्तमहावैवाकमहोत्सकर्माङ्गम् औपासनाग्नौ समदोषप्रागश्चित्तार्थं मतो देवदेवैष्णवतर्घोष्ये अवितिरमुन्यस्वाम् उदिरमुन्यस्वा स्वस्तिरमुन्यस्वा देवसविधप्रसवाम् ॐ मतो देवा अवन्तनागता विष्णुविचक्रमे पृथिव्या सप्तदा विस्वाहा इदं विष्णुविचक्रमे त्रेधानदते पदं समूढमस्य वागं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः तद्धर्माणधारकन् स्वाहा विष्णोः कर्माणि सतगता अवतानि वस्पसे इन्द्रस्य गज्जस्य का स्वाहा तद्विष्णोः परमं पदकं सा पश्यन्ति सूरयः दिवचक्षुरागतग् स्वाहा अद्यप्रासाय पण्यवोचाग्रवाकं वस्विन्दते विष्णोर्यत्परमं पदग् स्वाहा ॐ भूः स्वाहा ॐ भुवः स्वाहा ॐ शिवः स्वाहा ॐ भूर्भुवः स्वः स्वाहा अयुतेरमग्स्ताणधर्मग्स्ताहस्तिरमग्स्ताजवसविधप्रासाभिः। చూచి చూచి నీ పెండికి సోవాన పాడేముగాక నీ చేతలిట్టివని మేమెంచగలమా చూచి చూచి నీ పెండికి సోవాన పాడేముగాక నీ చేతలిట్టివని మేమెంచగలమా. श्रीमदादिनारायणस्य अचिन्त्या प्रतिशक्त्या भ्रियमाणस्य महाजलोकस्य मध्ये परिभ्रममाणानाम् अनेककोटिब्रह्माण्डानाम् एकतमे पृथं व्याप्तेजो वागुराकाशपदहङ्कारं व्यक्ता व्यक्तसप्तावरणैरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्तिश्रीवराह कूर्मानन्ताष्टदिग्गजा परिप्रतिष्ठितानाम् आतल वितल सुतल तलातल रसातल महातल पातालाख्य सप्तलोकानामूर्ध्वभागे भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षण्लोकानाम् अधो भागे महानालागमानस्य पणिराजशेषस्य सहस्रपणामणिमण्डलमण्डिते ऐरावत पुण्डरीक वामन कुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्याष्टदिक्तन्ति शुण्डातण्डोत्तम्बिते अमरावती तेजोवती संयमनी रक्षोमती सिन्धुमती गन्धवत्यलकावती यशोवतीति अष्टदेवपुरी विराजिते इन्द्राग्नेयमनिरुति वरुणवायुकुबेरगीशानाख्य अष्टलोकबालकपरिपालिते लोका लोकाचलवलगिते लवणे क्षुदिक्षीरसुद्धोदकाख्य सप्तार्णवपरिवृते जम्बोप्लक्षकुसक्रोजकसाल्मले पुष्कराख्य सप्तद्वीपद्वीपिते माहेन्द्रमणिदृक्षवत्पिन्द्य पारिजात्राख्य सप्तकुलपर्वतविराजिते भारत किं पुरुष हरीलावतपत्राश्वकेतुमाल हिरण्यकर्णकुर्वर्षाख्यिण वर्षाणां मध्ये भरतवर्षे इन्द्रकसेरुताम्रकमस्ति पुन्नागन्धर्वसौम्यवर्णभरताख्य नवखण्डानां मध्ये भरतखण्डे महासौरोरुहाकार 50 कोटियोजनविस्तीर्ण भूमण्डले लक्षयोजनविस्तीर्ण जम्बूद्वीपे दण्डकारण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवन्ती कुरुक्षेत्रादि समवद्यनेकागा पुरदिग्भागे मेरोर्दक्षिणे पार्श्वे श्री आदिवराह क्षेत्रे वेङ्कटाचले सकलदेवता सन्निधौ मम अनेकजन्मसु इह जन्मनि च एतक्षणपर्यन्तं बाल्ययौवनकौमारवार्धकेषु हसे प्रकाशे च आवृत्त अनावृत्त महापातकादि समसृतक्षगार्धं तदपूर्वेषां दशापरेषां मद्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलोहित धामातपसङ्घात कालसोत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य श्रीहरलोके निवासित्यर्थं द्विगुणीकृत अग्निष्टोमतरात्राप्तो नियाम सान्तवनवाजपेय पौण्डरीक अश्वमेधादि तदक्रतो पुण्यबलावाप्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्यमिति चतुर्मोक्षबलसिद्ध्यर्थं श्री विकणो मुनीन्द्रमतानुसारिभिः भृग्वादिन्मन्वादिष्टादिभिः दिव्यमहर्षिभिरुक्त गृह्यधर्मशास्त्र पुराण इतिहास प्रतिपादित कन्यादान कल्पोक्त सकलबलावाप्यर्थं कन्यादानं करिष्ये। अस्य श्रीमदादिनारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगण गाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य सुदर्शन पाञ्चजन्य कौमोदकी नन्दक शारङ्गादि द्विपञ्चायुधरस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैकासभगवच्छास्त्रोक्तमार्गेण आङ्गीर्ष भारगस्पत्य भारद्वाजत्रगानुषय प्रवरान्वित भारद्वास गोत्रोद्भवस्य पञ्चव्यूहविभेदेन प्रवर्तमानस्य परतत्त्व विभवव्यूह अन्तर्यामि अर्चावतारस्वरूपस्य श्रीमहाविष्णोः परब्रह्मणो नप्त्रे आङ्गीर्ष भारगस्पत्य भारद्वाजत्रगानुषय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृतिस्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणोऽख्यातिवशात् उत्पत्तिस्त्रयकारणभूतस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राय आङ्गीर्ष भारगस्पत्य भारद्वाजत्रगानुषय प्रवरान्वित भारद्वास गोत्रोद्भवस्य समस्तदेवता निकुट मकुटमनगण विजृम्भित पादारविन्दस्य अर्चावतार प्रद्युम्नावतारस्य श्रीमहाविष्णोः आदिनारायण शर्मणः पुत्राय आङ्गीर्ष भारगस्पत्य भारद्वाजत्रयानुषय प्रवरान्वित भारद्वास गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहार केयूर दिव्याभरणभूषिताय श्रीवत्साङ्कित वक्षस्काय दिव्यकौस्तुभालङ्कृताय दिव्यपीताम्बरधराय दिव्यमाल्याशोभिताय प्रपन्न पारिजाताय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्यात्मत नित्ययौवन स्वभावलावण्य तेजोरत्नाकराय सकलशाकाध्यायिनो अखिललोकपवित्रगोत्राय श्रवणनक्षत्रे मकररासौ जाताय। श्री श्रीनिवास स्वामी परब्रह्मणे वराग भार्गवच्यवन आप्नुमान औरविद्र पञ्चानुषय प्रवरान्वित भार्गवसगोत्रोद्भवीं सर्वालङ्कारवतीं प्रातुनां सुराङ्गना संसेवितपादारविन्दां श्रीमहाविष्णोः वक्षस्थलनिवासिनीम् आनन्दगुणात्मिकां मूलप्रकृतिरूपाम् उत्तरपुलिनक्षत्रे कन्यारासौ जातां मृगोः सङ्कल्पतनकां श्रीदेवी नाम्नीमिमां कन्यां प्रणीमहे दास्यामि। काश्यपावत्सारणे त्रिवत्रगानुषयप्रवरान्वितां काश्यपसगोत्रोद्भवीं सर्वालङ्कारवतीं सकलसुराङ्गना संसेवितपादारविन्दां श्रीमहाविष्णोः अत्यन्तमनोहरीम् अत्यन्तसौन्दर्यवतीं बहो श्यामलाङ्गी रेवती नक्षत्रे मीनरासौ जातां कसबप्रजापतेः सङ्कल्पतनकां भूदेवी नाम्नीमिमां कन्यां प्रणीमहे दास्यामि। कन्यां कनकसम्पन्नां कनकाभरणैर्युतां दास्यां विष्णवे ब्रह्मलोकजिगीषयां कन्यां सलङ्कृतां साध्वीं श्रीलासमेधसे जगतोऽहं प्रगच्छामि धर्मकामार्थिसिद्धये विश्वम्बरा सर्वभूता साक्षिणः सर्वदेवता इमां कन्यां प्रदास्यामि पिणीनाथ कमलापतिः कन्यादानमुहूर्तः मुहूर्तोऽस्तु। ओम नमो वेंकटेशाय। भगवान वेंकटेश्वर स्वामी बालाजी के इस परम पवित्र कल्याणोत्सव में अब मंगल सूत्रों का प्रक्षालन किया जा रहा है। माता को बांधने वाले दोनों मंगल सूत्र माताओं को ग्रहण करवाए जाएंगे, धारण करवाए जाएंगे अर्चक स्वामी द्वारा। भगवान श्री वेंकटेश्वर स्वामी का प्रतिनिधित्व करते हुए अर्चक स्वामी माताओं को धारण करवाएंगे। यह परम पवित्र अवसर है। वैदिक विवाह में सर्वाधिक महत्वपूर्ण एवं महिमामय क्षण है मांगल्य धारण का। भगवान वेंकटेश्वर स्वामी बालाजी की ओर से ये मंगल सूत्र माताओं को बांधे जा रहे हैं। परम पिता का यह परिणय लीला है भगवान की कि हम सब इस परम पवित्र परिणय लीला के साक्षी बने हुए हैं। भगवान वेंकटेश्वर स्वामी बालाजी का यह शुभ विवाह प्रतिदिन दोपहर 12 बजे संपन्न होता है और इसे हम सीधा प्रसारण द्वारा देख पाते हैं। भगवान वेंकटेश्वर स्वामी की यह परिणय लीला अत्यंत ही आनंदोल्लास से हमें भर देती है। ऐसी पर प्रकृति, ऐसी भगवान की यह परम पवित्र लीला हमारे सौभाग्य कारण ही हमें प्राप्त हो रही है। इसका दर्शन भगवान श्री कृष्ण ने भगवत गीता के 9वें अध्याय के 31वें श्लोक में कहा है, विप्रम भवति धर्मात्मा शश्वशांतिम निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति। अर्जुन से भगवान ने कहा भक्ति की महत्ता बताते हुए कि मेरा भक्त शीघ्र ही धर्मात्मा हो जाता है और सदा रहने वाली परम शांति को प्राप्त होता है। सदा सदा के लिए वह शांति को प्राप्त कर लेता है। हे कुंती पुत्र अर्जुन, हेतु निश्चय पूर्वक सत्य जान कि मेरा भक्त कभी नष्ट नहीं होता। वह इसलिए भगवान ने कहा है कि भक्त का जो योगक्षेम है वो भगवान उसका निर्वहन करते हैं। योगक्षेम, योग मने जो नहीं है वह दे देते हैं और क्षेम मतलब जो है उसकी रक्षा करते हैं भगवान। और भगवान को मालूम है कि हमें क्या हमारे लिए कल्याणकारक है। वे जो देंगे वे हमारे कल्याण के लिए ही देंगे। सदा सदा के लिए आनंदित करने के लिए ही वे हमें जो भी प्रदान करेंगे। भगवान श्री कृष्ण का यह गीता ज्ञान हम सब मानव समाज के लिए अत्यंत ही महत्वपूर्ण है। इसे यदि हम इसको आत्मसात करें तो यह हमें मुक्त कर सकता है। अमूल्य मुक्ति हमें प्राप्त हो सकती है। इसी प्रकार भगवान ने श्री कृष्ण ने श्रीमद् भगवत गीता के 7वें अध्याय का 14वें श्लोक में कहा है कि देवी हेषा गुणमयी मम माया दुरंत्यया मामेव ये प्रपद्यन्ते मायामेताम तरन्ति ते। प्रकृति के 3 गुण सत रज तम से निर्मित ये मेरी यह माया अत्यंत दुस्तर है, इसे कोई पार नहीं कर सकता। केवल वही भक्त इसे जीत सकता है जो पूर्णतः मेरे प्रति अपना समर्पण कर दे, यानी कि पूर्णतः भक्ति करे। भगवान का यह उद्घोष है कि इस परम दुस्तर माया से केवल मेरा भक्त ही इसको पार कर सकता है, यानी कि हम भगवान की भक्ति करें तो वे प्रसन्न होकर हमें मुक्त कर देंगे। हम भावनात्मक बंधनों से जकड़े हुए हैं। ये भावनाएं सत रज तम त्रिगुणात्मक प्रकृति में हम फंसे हुए हैं और यहाँ पर हम नाना प्रकार के दुख भोग रहे हैं। वास्तविक रूप से देखा जाए जो यहाँ पर हमें सुख के रूप में दिख रहा है वह भी दुख ही है। इसलिए इस प्रकृति के सुख को सुख न माने। यहाँ जो सुख मिल रहा है वह अंततः दुख में ही परिवर्तित होने वाला है। हम जितना भी मोह किसी से रखेंगे तो उसके बिछड़ जाने पर हम उतना ही दुखी हो जाएंगे। कामना पूर्ण होने पर मोह होगा और कामना पूर्ण न होने पर क्रोध आएगा। हर तरीके से यहाँ पर संकट ही संकट है। इसलिए इस माया से दूर होना है तो भगवान के प्रति भक्ति बढ़ानी होगी। ये देखिए मंगलसूत्र के दर्शन कीजिए। भगवान तान् हस्ते कुरुता अदह सीता सावित्री श्रीदेव्यै नमः। मांगल्यधारणं करोमि। प्रजापतिः समगं राजा नमसृजत तन्त्रयो वेदा अन्वसृज्यन्त तान् हस्ते कुरुत अदह सीता सावित्री भूदेव्यै नमः। मांगल्यधारणं करोमि। मांगल्यधारणमुहूर्तः समुहूर्तोऽस्तु। देवतानागुंसोऽस्य प्रजां नयति मृत्युपाशात् तदयगुं राजामृतामयकस्त्रे पौत्रमगन्नरोधात् स्वाहा। इमामग्निस्तागतां गार्हपत्य प्रजामस्यैन दीर्घमायुः असोऽन्यपस्ता जीवतामस्तु माता पौत्रमानन्द प्रपच्यदाग स्वाहा पवृत्तं च स्वाहा चतुस्य स्वाहा आगोतं च स्वाहा आगोतस्य स्वाहा विज्ञातं च स्वाहा विज्ञानं च स्वाहा मनश्च स्वाहा शक्वरेश्च स्वाहा दृढश्च स्वाहा पूर्णमाच्च स्वाहा बृहच्च स्वाहा रथन्तरं च स्वाहा ॐ भूः स्वाहा ॐ भव स्वाहा ओं शिव स्वाहा ॐ भूर्भुवः स्वः स्वाहा हवितेरमक्कुस्ताधरमक्कुस्ताधस्तिरमक्कुस्तादेवसविधप्रासाभिः प्राणानागम्यास्यां श्रुतौ श्रीनिवासस्वनः वैवाहिकमहोत्सवकर्माङ्गम् औपासनाग्नौ लाजहोमं करिष्ये। हवितेरमन्यस्व सहस्तिरमन्यस्व देवसवितप्रसुवान् हिमान् लाजानामित्यपि गार्ग्याम्। इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनात् तदग्नेरणमन्यताम् इयन्नार्यपब्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेदन्तां ज्ञातयो मम स्वाहा। इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनात् तदग्नेरणमन्यताम् इयन्नार्यपभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेदन्तां ज्ञातयो मम स्वाहा। इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनात् तदग्नेरणमन्यताम् इयन्नार्यपभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेदन्तां ज्ञातयो मम स्वाहा। ॐ भूः स्वाहा ॐ भवः स्वाहा ॐ शिवः स्वाहा ॐ भूर्भुवः स्वः स्वाहा अवितेरमक्कुस्तादेरमक्कुस्तादस्तिरमक्कुस्तादेवसविधप्रासाभिः प्राणानागम्यां अस्यां श्रोतो श्रीनिवासस्वनः वैवाहिकमहोत्सवकर्माङ्गमोपासनाग्नौ हजहोमान्ते सदोषप्रागस्थितार्थं मतो देवतवैष्णवतर्घोष्ये हरितिरपुण्यस्व मृतिरपुण्यस्व षष्ठिरपुण्यस्व देवसवितप्रसव ॐ मतो देवा अवन्तनागतो विष्णुविचक्रमे पृथिव्या सप्तदापि स्वाहा इदं विष्णुविचक्रमे त्रेधानदते पदं समोढवस्यमाकं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपाधाभ्यः स्वधर्माणि धारयन् स्वाहा विष्णोः कर्माणि श्रुतिगतो अवतरपदे इन्द्रस्य गज्जस्य का स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः द्युजक्षरागतज्ञ स्वाहा हद्यप्रासोपण्यमोजाग्रवाकं पश्यन्ते विष्णोर्यत्परमं पदज्ञ स्वाहा ॐ भूः स्वाहा ॐ भुवः स्वाहा ॐ शिवः स्वाहा ॐ भूर्भुवः स्वः स्वाहा अवितेरमक्कुस्तादेरमक्कुस्तादस्तिरमक्कुस्तादेवसविधप्रासाभिः प्राणानागम्यान् अस्यां श्रुतौ श्रीनिवासस्वनः वैवाहिकमहोत्सवकर्माङ्गमोपासनाग्नौ क्रमसाद्गुण्यात्तपृष्टान्तहोमं करिष्ये। अवितिरमुण्यस्व मृतिरमुण्यस्व स्रस्तिरमुण्यस्व देवसवितप्रसुमा ॐ जयस्कर्मणो त्रीणिचं विद्वान् हिमाकरम् अग्नये स्वाहा अग्नयेन्नादाय स्वाहा अग्नयेन्नपतये स्वाहा प्रजापतये स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवादिष्टकं सर्वत्रैवानादिष्टं तदमुष्मै स्वाहा अग्नये सृष्टिकृते स्वाहा वास्तुपते नमो वास्तुपतये स्वाहा यन्म आत्मनो मिन्दाबोधग्नस्तत्मनः जतवेदान् वचर्षणि स्वाहा पुनरण्डे चक्षुदात् प्रनिन्दरो बृहस्पतिः पुनर्मे अश्रां चक्षुरात्मक्षो स्वाहा इष्टेभ्यः स्वाहा मृदुनष्टेभ्यः स्वाहा बहिषं दृष्ट्यै स्वाहा निष्कृत्यै स्वाहा दौराद्यै स्वाहा देवीभ्यः स्वाहा तनोभ्यः स्वाहा हृद्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा ॐ येदो ओषधीमहि स्वाहा समिधसि तेजस्ते जोमयिदेहि स्वाहा यमस्य धीमहि मृत्योर्मे पाहि स्वाहा सूर्यस्य धीमहि चक्षुर्मे पाहि स्वाहा सोमस्य धीमहि चित्तं मे पाहि स्वाहा वायोर्धीमहि प्राणान् मे पाहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मे पाहि स्वाहा अग्निर्भक्तज्ञ स्वाहा वेदर्भक्तज्ञ स्वाहा द्योर्भक्तज्ञ स्वाहा पृथिवीभक्तज्ञ स्वाहा अग्निर्जीर्णज्ञ स्वाहा वेदर्जीर्णज्ञ स्वाहा द्योर्जीर्णज्ञ स्वाहा पृथिवीजीर्णज्ञ स्वाहा सप्तते अग्ने समितः सप्त जग्माः सप्त ऋषयः सप्त धाम प्रियाणि सप्त होत्राः गृधात्मा गच्छन्ति सप्त गौणीराप्रणस्वागतेन स्वाहा सुदान विद्वानष्टभृतेन पूर्णमागतिं मनसा प्रजापतये स्वाहा। आज्यशेषम् इन्द्रागजुहामि स्वाहा। अग्निस्त्रिपद वेदस्त्रिपद द्यौस्त्रिपद पृथिवीस्त्रिपद ब्रह्माद्यास्तृप्यन्ताम् अवितेनमक्वस्तातेनमक्वस्तादेवसविधप्रासाभिः दक्षिणमुत्तरतो वायतां देवताभ्यो नमः। यदा सुखं यदा स्तविदुष्टां सुमनार्थं क्षेमाय पुनरागमनाय च पवित्रं मे भूयाः पूर्णमसि पूर्णं। प्राच्यां विष्णुः सदनमसि सर्वां प्रथमोक्त्या ग्रन्थिं विसृज्य अद्भिप्रोक्ष्य आप्यायन्तामिति होति। आप्यायन्तामापपोषतगामर्तां वृषतगच्छवं गच्छतो न वृष्टिमेरय स्वाहा। शुद्यन्तां देवसदनकं शुद्यन्तां देवसदनं भूतिस्माते लभते नित्यकं सर्वयज्ञकृतं भवेत्। अग्निमाकृतयार्भूतिः आदित्यः सोमो नमः। त्रगाकुशं जमदग्ने कस्यवस्य त्रगाकुशं यद्देवानां त्रगाकुशं तन्मे अस्तु त्रगाकुशं। दीर्घायत्वागा बलागा सतागा सतं च वर्चसे त्रगाकुशम्। सर्वयज्ञकृतं भवेत्। अग्निमागतयोर्भूतिः आदित्यः सोमो नमः। त्रगाकुशं जमदग्ने कश्यपस्य त्रगाकुशं यद्देवानां त्रगाकुशं तन्मे अस्तु त्रगाकुशं। त्रगाकुशम् आपो विष्टामयापवस्थानभूर्धे दातना आपो जनयताचनः यत्ते अग्ने तजस्तेनाहं तेजस्ते। मगे मगे प्रजां मगे सोऽप्यो प्रोदो ददातु। मन्त्रहीनं क्रियाहीनं भक्तिहीनं हुतासनां परिपूर्णं तदस्ते प्राजक्तमेषाणि होमकर्मात्मकानि वै प्राणतेषामशेषेणाकृष्टानुस्मरणं कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वावात् करोमि यच्च सकलं परस्मै नारायणाय समर्पयामि। सर्वं श्री श्रीनिवासार्पणमस्तु। ब्रह्मणे नमः। सोमाय नमः। पुनःपाद्यं पुनरारोग्यं पुनराचौर्यं समर्पयामि। यदा सुखं यदा स्तमदृष्टाभ्यां सुवर्णार्थं क्षेमाय पुनरागमनाय च अग्नये नमः। अग्नये नमः। आज्योपहारं समर्पयामि। अग्नये नमः। आदित्योपरक्षणाय ब्रह्मार्पणमस्तु। सर्वं श्री श्री भुवनीडा समेत श्री श्रीनिवासार्पणमस्तु। परमात्मा श्री वेंकटेश्वर स्वामी बालाजी के इस कल्याणम का पूर्णाहुति संपन्न हुई है। सभी देवों को उनके उनके हव्य प्रदान करके ससम्मान विदा किया गया है। अब परम पवित्र वारणमायरम का यह पवित्र पारंपरिक क्रिया संपन्न की जा रही है। इसमें वर के तरफ से अर्चक स्वामी एवं वधुओं के तरफ से अन्नमाचार्य महाराज के वंशज इसमें भाग ले रहे हैं। यह परम पवित्र परंपरा है। यह वारणमायरम का भगवान के विवाह उपरांत अब भगवान के इस परम पवित्र वारणमायरम के पश्चात अर्चक स्वामी भगवान के गले में पहनी हुई पुष्पमाला को उतार करके दोनों माताओं को बारी बारी से पहनाएंगे। माता श्रीदेवी भार्गव गोत्र में उत्तर फाल्गुन नक्षत्र के कन्या राशि में प्रकट हुई हैं माता श्रीदेवी, और माता भूदेवी कश्यप गोत्र में रेवती नक्षत्र के मीन लग्न में प्रकट हुई हैं माता भूदेवी। इन दोनों माताओं के साथ जगत पिता श्री वेंकटेश्वर स्वामी बालाजी का परम पवित्र यह विवाह संपन्न हो रहा है, जिसे श्रीवारी कल्याणम के नाम से हम सब सोल्लास सानंद मनाते हैं और इस समस्त सृष्टि को का मंगल करने की कामना के साथ हम भगवान की अभ्यर्थना करते हैं। अर्चक स्वामीगण वैखानस आगमोक्त पद्धति के अनुसार भगवान का पूजन कर रहे हैं। यद्यपि सभी तीर्थों सभी मंदिरों का अपना अपना पूजा विधान होता है, और ये जो यहाँ पर तिरुमला के पवित्र आनंद निलयम मंदिर में वैखानस आगमोक्त पद्धति का अनुपालन किया जाता है। यह परंपरा शुरू से चली आ रही है भगवान के पूजा विधान की। वैखानस आगमोक्त पद्धति के ये सब अर्चक गण प्रकांड विद्वान हैं। ये देखिए भक्तों को, ये सब कल्याण वेदिका के समक्ष स्थान पाए हुए भक्त हैं। सौभाग्यशाली वे सांसारिक कामनाओं को भूल करके भगवान के शरण में बैठे हुए हैं। अभिभूत हैं वे इस परम पवित्र कल्याणम का दर्शन करके। गृहस्थों को यहाँ प्रवेश मिलता है कल्याणम में। ऑनलाइन टिकट बुकिंग होती है 3 महीना पहले, और उसके बाद और भी समय पर इसकी टिकट ऑनलाइन बुक कर सकते हैं हम कंप्यूटर के TT Devasthanams website पे जा कर के। इस प्रकार से यह पवित्र कल्याण प्रतिदिन दोपहर 12 बजे संपन्न होता है नित्य। इसलिए भगवान को नित्य कल्याण चक्रवर्ती भी कहा जाता है। ये सुमधुर जो इनका सर्वमंगल स्वरूप है, दोनों उभय देवियों के साथ परम पिता का दर्शन करें। चरण उनके दृष्टिगोचर हो रहे हैं, उन चरणों में अपनी आस्था को प्रकट करें। పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. नाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। नारायणाय।